नमस्ते, अद्य वयं द्वितीयसर्गे सप्तपञ्चाशत्तमं श्लोकं द्रक्ष्यामः। आदौ श्लोकं पठामः। किमप्यहिंस्यस्तव चेन्मतोऽहम्। यशः शरीरे भव मे दयालुः। एकान्तविध्वंसिषुमद्विधानाम्। पिण्डेष्वनास्था खलु भौतिकेषु। किमप्यहिंस्यस्तव चेन्मतोऽहम्। यशः शरीरे भव मे दयालुः। एकान्तविध्वंसिषुमद्विधानां। पिण्डेष्वनास्था खलु भौतिकेषु। पदच्छेदः किम् अपि अहिंस्यः तव चेत् मतः अहं यशः शरीरे भव मे दयालुः। एकान्तविध्वंसिषु मद्विधानां। पिण्डेषु अनास्था खलु भौतिकेषु। अत्र स्थूलतया आदौ अर्थं पश्यामः। दिलीपस्य कथनम् अत्र अर्थगर्भितमस्ति। सः वदति, यदि त्वं चिन्तयसि अहम् अवध्यः, एषः मारयितुं न योग्यः इति यदि भवान् चिन्तयति, तर्हि कृपया पुनः चिन्तयतु। मम यशसि दयां कुरु, मयि दयां कुरु इति न वदति। सामान्यतया याचकः यः प्राणरक्षणं याचते सः किं वदति? मयि दयस्व, मां मा मारय। अत्र दिलीपः विपरीतं वदति, यदि त्वं मां न मारयसि, धेनुं मारयसि, मां च त्यक्ष्यसि, तर्हि अहं गुरोः पुरतः कथं स्थास्यामि? पुनः मम अपयशः अपि भवति। तर्हि मम अपयशसः विषये एकवारं चिन्तय त्वं। मम यशसि दयां कुरु, कारुणिकः भव। अस्य यशः क्षीणं भवति खलु इति त्वं चिन्तय इति दिलीपः वदति तम्। कारणम् अग्रे वदति, यतः एकान्तविध्वंसिषु सर्वेषां मर्त्यानां, ये भूलोके मनुष्यशरीरम् अथवा जीवानां प्राणिनां शरीरं धरन्ति, तेषाम् एकः अन्तः निश्चितः। कः अन्तः? मरणं, मृत्युः। तर्हि तादृशाः एकान्ताः इति उच्यन्ते। एकान्त इत्युक्ते अन्य अर्थः अस्ति निश्चयेन इति। अतः जातस्य हि ध्रुवो मृत्युः, एकान्तविध्वंसिषु सर्वेषां मरणं प्रति गतिः अस्ति एव। विनाशशीलाः वयं, तर्हि मादृशानां विवेकिनां अहं देहात्मभेदं जानामि। आत्मा शाश्वतः, देहः नश्वरः इति अहं सम्यक् जानामि। मादृशानां, ये देहात्मभेदं विवेकं धरन्ति, येषां देहात्मविवेकः अस्ति, मादृशाः पिण्डेषु शरीरेषु आस्थां न कल्पयन्ति। शरीरेषु तेषाम् आसक्तिः एव न भवति इति दिलीपस्य कथनम्। इदानीं वयम् अन्वये तस्य विवरणं पश्यामः। प्रथमम् अस्ति
मतः अस्ति। अत्र तव मतः अथवा त्वया अहम् एवं मतः अस्मि इति अर्थमपि वयं ग्रहीतुं शक्नुमः। कस्य मतः? तव। कीदृशः तव मतः? अहिंस्यः अहम् इति तव मतः अस्ति चेत् भव। कः? त्वं भव। कीदृशः त्वं? दयालुः त्वं। कस्मिन् दयालुः? यशःशरीरे मयि। कस्य यशःशरीरे? मे। यशः एव यशः शरीररूपं धारयति इति चिन्तय। अतः मम यशसः विषये चिन्तय, मम शरीरस्य विषये मा चिन्तय इति वदति सः। अग्रे पुनः क्रियापदम् अस्ति, अस्ति इति अध्याहृतं। का अस्ति? अनास्था। केषाम् अनास्था? मद्विधानां, मादृशानां। केषु अनास्था? पिण्डेषु। कीदृशेषु पिण्डेषु? भौतिकेषु। पुनः कीदृशेषु पिण्डेषु? एकान्तविध्वंसिषु। इदानीम् अन्वयम्, अन्वयवाक्यं किमपि अहं तव अहिंस्यः मतः चेत् मे यशःशरीरे दयालुः भव। मद्विधानाम् एकान्तविध्वंसिषु भौतिकेषु पिण्डेषु अनास्था खलु। अन्वयार्थं पश्यामः। किमपि, किं वा अहं, यदि वा इति अर्थः। तव अहिंस्यः मतः चेत्, तव मतः, तव विचारः, एषः अहिंस्यः, अहम् अहिंस्यः इति तव विचारः चेत् मे, मम यशःशरीरे, यशः एव शरीरं, तस्मिन् वस्तुतः पुरतः दृश्यमानं यद् शरीरं तत्तु नश्वरं, किन्तु यशः तस्य मरणस्य अनन्तरमपि तनुते किल, यशः भवति, व्याप्य लोके तिष्ठति। अतः तस्य यशसः विषये चिन्तय। तत् यशः एव शरीररूप रूपधृक् इदानीं तव पुरतः अस्ति इति चिन्तय इति सः वदति। दयालुः भव, कारुणिकः भव। किमर्थं दयालुः भव इति वदति इति चेत्, वयं कस्मिन् दयां कुर्मः, किमर्थं दयां कुर्मः? तस्य हिताय, कस्यचित् हितं भवतु इति चिन्तयामः चेत् दया भावः अस्ति इति अर्थः। कदाचित् माता पुत्रं ताडयति, तर्हि माता दयालुः वा न वा? दयालुः एव, यतः सा पुत्रस्य भविष्यतः विषये जागरूका अस्ति। इदानीं सा तं लालयति, न ताडयति अथवा तस्य परिष्कारं न करोति चेत् सा दयालुः न भवति वस्तुतया। लोकः तामेव निन्दति, यतः त्वं पुत्रस्य पालनं सम्यक् न करोषि इति। तथैव अत्र दयालुः नाम मम शाश्वतिकहितं यदस्ति तस्मिन् विषये चिन्तय। नश्वरशरीरस्य रक्षणं भवतु वा न वा, तस्मिन् विषये मा चिन्तय इति तस्य कथनम्। मद्विधानां, मादृशानां, विवेकिनाम् इति अध्याहृतं। मद्विधानां, मादृशानाम्। एकान्तविध्वंसिषु भौतिकेषु पिण्डेषु, पिण्डेषु इत्युक्ते शरीरेषु, पदद्वयम् अत्र विशेषणपदम्। एकान्तविध्वंसिषु पिण्डेषु भौतिकेषु पिण्डेषु, कीदृशशरीरम्? एकान्तविध्वंसिषु शरीरेषु पिण्डेषु। एकान्तम् इत्युक्ते अत्र अवश्यं, निश्चयेन, निश्चयेन विनाशं गच्छति किल शरीरं, तर्हि
एकान्तविध्वंसी अस्ति देहः, एकान्तविध्वंसिषु देहेषु विनाशशीलेषु, विध्वंसिनः देहाः एते। पुनः शरीरं कीदृशमस्ति? भौतिकं शरीरं, पृथिव्यादीनां पञ्चभूतानां विकाराः एव किल। अतः भौतिकेषु पिण्डेषु शरीरेषु अनास्था खलु, अनपेक्षा एव। तत्र अस्माकं रुचिः वा अभिरुचिः वा अभिलाषः वा तत्र तस्य रक्षणे तत्परता वा न भवति। कस्य रक्षणे तत्परता भवति? कर्तव्यस्य पालने, धर्मरक्षणे, यशसः रक्षणे, कुलस्य यशसः रक्षणे, एतेषु विषयेषु एव आस्था भवति, न तु शरीरविषये इति तस्य आशयः। अतः अत्र दिलीपेन यद् उच्यते तत्र बहूनां पदानां विषये किञ्चित् अवलोकनम्, अर्थावलोकनं कुर्मः चेदेव तात्पर्यं यद् विवक्षा अस्ति, या विवक्षा अस्ति तद् वयम् अवगन्तुं शक्नुमः। दिलीपः अवदत्, किम् अवदत्? अहम् अवध्यः इति यदि चिन्तयसि तर्हि सकृत् मम यशसि कारुणिको भव, न तु मम शरीरे, यतः यशः एव शरीररूपं धृतवत् अस्ति तव पुरतः। यश शरीरं रक्षितं किन्तु यशः नष्टं भवति किल, तर्हि तादृशशरीरधरणेन किं प्रयोजनम् इति तस्य भावः। अतः मम यशसः विषये चिन्तय, ननु मुख्यम् उपेक्ष्य अमुख्यशरीरे कः अभिनिवेशः इति अत्र मल्लिनाथटीकायां वाक्यं दत्तं। मुख्यम् उपेक्ष्य, मुख्यं किम्? इदानीं कर्तव्यपालनं, यशसः रक्षणं, धर्मरक्षणम् इति, तद् मुख्यं, तद् उपेक्ष्य, तस्य उपेक्षां कृत्वा अमुख्यशरीरे कः अभिनिवेशः, शरीरस्य विषये तावती आसक्तिः कुतः, न अपेक्षितं तत् इति। अतः सः वदति आत्मन आत्मानात्मविवेकयुक्ताः, आत्मा कः अनात्मा कः, शरीरं किम् इति द्वयोर्मध्ये सम्यक् भेदं विविच्य ये जानन्ति तादृशाः मादृशाः जनाः नश्वरशरीरस्य विषये आसक्ताः नैव भवन्ति इति वदति दिलीपः। अत्र विषयद्वयम् अवलोकयितुं योग्यं भवति। एकं सः वदति दयस्व, इत्युक्ते दयां कुरु, मयि कारुणिकः भव। दया नाम किं? सामान्यतया लोके वयं जानीमः दया इत्युक्ते कस्मिंश्चित् हृदयं द्रुतं भवति, कष्टपतितः कोऽपि अस्ति चेत् तस्मिन् मनः जनः दयते, ईश्वरः दयालुः इति वदामः। दयापदस्य व्याख्यानं मत्स्यपुराणे एवं दत्तमस्ति, हलायुधकोशे, आत्मवत् सर्वभूतेषु यो हिताय शुभाय च वर्तते सततं हृष्टः, क्रिया ह्येषा दया स्मृता। सर्वभूतेषु हिताय शुभाय च यः वर्तते, आत्मवत् वर्तते। उदाहरणं पश्यामः, कोऽपि शूरः अस्ति, वीरः, तस्य पुत्रः, सः इदानीं सेवानिवृत्तः, सः युद्धं कर्तुं न शक्नोति, वयोवृद्धः, किन्तु तस्य पुत्रः युद्धभूमिं गच्छति। सः किम् उक्त्वा तं प्रेषयति? तव देहस्य रक्षणं कुरु, अथवा जागरूकः भव, अपायं मा स्वीकुरु इति न वदति। प्राणाः गच्छन्ति चेत् गच्छन्तु नाम, किन्तु तव कर्तव्यस्य पालनं कुरु,
शौर्यं प्रदर्शय पराक्रमं प्रदर्शय देशस्य रक्षणं कुरु इति एव वदति किल तत्र अत्र दया इत्युक्ते सः एव अर्थः आत्मवत् सर्वभूतेषु यः हिताय शुभाय च वर्तते इति सिंहः स्वविषये चिन्तयति किल मया कथञ्चित् वृक्षस्य रक्षणं करणीयं तथैव हे सिंह मयापि धेनोः रक्षणं करणीयं मम कर्तव्यम् इति मम विषये अपि चिन्तय इति वदति दिलीपः दया अनन्तरं यशः यशः इति पदम् अश्नुते व्याप्नोति इति यशः इति व्युत्पत्तिं तत्र कोशे व्युत्पत्तिं दर्शयति कोशः कीर्तिः यशः इति यद्यपि समानार्थकपदे तथापि किञ्चित् सूक्ष्मभेदः अस्ति दानादिप्रभवा कीर्तिः शौर्यादिप्रभवं यशः इति उच्यते दानादिकर्माणि कृत्वा यत् ख्यातिं प्राप्नोति यां ख्यातिं प्राप्नोति तद् कीर्तिः इति उच्यते शौर्यादिपराक्रमादिकं प्रदर्श्य यत् यां ख्यातिं प्राप्नोति तद् यशः इति उच्यते अतः मम यशसः विषये भवान् श्रद्धां कुरु इति तस्य कथनम् इदानीं पदविवरणं पश्यामः अहिंस्यः हिंसितुं योग्यः हिंस्यः न हिंस्यः अहिंस्यः यशःशरीरे यशः एव शरीरं यशःशरीरं तस्मिन् समस्तपदं यशःशरीरे इति मद्विधानां मम विधा इव विधा येषां ते मद्विधाः तेषां मै टैप् आफ् पीपल् इति वदन्ति किल तत् मद्विधाः जनाः एकान्तविध्वंसिषु एकान्तं विध्वंसिनः एकान्तम् इत्युक्ते अत्र निश्चयेन नियतेन लोकस्य नियतिः अस्ति किल मर्त्यलोके जातस्य हि ध्रुवो मृत्युः ध्रुवं जन्म मृतस्य च इति तदेव एकान्तम् इति अर्थः अत्र एकान्तविध्वंसिनः तेषु भौतिकेषु भूतानां विकारः भौतिकाः तेषु अनास्था न आस्था अनास्था आलम्बन अवस्थानयत्न अपेक्षासु कथ्यते इति विश्वकोशे दत्तम् सकृत् श्लोकं पठामः किमप्यहिंस्यस्तव चेन्मतोऽहं यशःशरीरे भव मे दयालुः एकान्तविध्वंसिषु मद्विधानां पिण्डेष्वनास्था खलु भौतिकेषु समापयामः पुनः अग्रिमं श्लोकम् अग्रिमसप्ताहे गुरुवासरे इदानीं शान्तिमन्त्रं सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामया सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्तिः शान्तिः शान्तिः